पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। वन्दे वृन्दावनचरं वल्लवी जनवल्लभं जयन्ती सम्भवं धाम वैजयन्ती विभूषणम्। सर्वैः द्रष्टुं शक्यते किल? दृश्यते वा? अहं भगिनी अस्मि। दृश्यते। कौसल्या भगिनी अस्ति वा? पुनस्मरणार्थं न खलु? न भगिनी। नमः सर्वेभ्यः। गतवर्गे वयं श्लोकद्वयम् अधीतवन्तः। 69तमः श्लोकः, 80तमः श्लोकश्च। तत्र 69तमः श्लोकः। अधुना एतस्य श्लोकस्य पुनस्मारणं करिष्यामः। जाता निखिल वेदानाम् उत्तमाङ्गोपधानतः त्वत्पादकमलादेशा त्वदेकाधीनधारणा। अत्र कविवरः वदति, त्वाम् एकम् आश्रित्य तिष्ठति एषा त्वया रक्षणीया इति भावः। भारातिशयात् एषा इदानीं बहु क्लेशम् अनुभवति, त्वाम् एव आश्रयति। कीदृशी एषा इति अस्मिन् श्लोके वदति। त्वत्पादतः समुत्पन्ना। कीदृशं त्वत्पादयुगलं? तद् सर्वासाम् उपनिषदां वेदानां शिरोभागः उत्तमाङ्गं यदस्ति उपनिषत्, तासाम् उपनिषदाम् आश्रयभूतं स्थानम्। उपनिषदाम् उपधानवत् तव पादः, तव पादयुगलं ततः समुत्पन्ना। तादृशी एषा त्वयि एव आश्रित्य तिष्ठति इति हेतोः त्वमेव अस्य रक्षकः भवसि इति। अग्रिमं श्लोकम् 80तमः श्लोकः। यदि तथा न करोषि त्वं, यदि अस्याः रक्षणकार्ये तत्परः न भवसि, तर्हि किं भवति? पृथिवीं परितः समुद्रजलं येनां निमज्जयन्ति इति वदति। यदि न त्वरते नाथ भारव्यपनये भवान् प्लावयिष्यन्त्युदन्वन्तः पृथिवीं पृथुवीचयः।
हे प्रभो यदि हे नाथ यदि त्वं न त्वरसे कस्मिन् कर्मणि अस्याः भारव्यपनये भारस्य दूरीकरणे यदि न त्वरसे तर्हि उदन्वन्तः समुद्राः कीदृशाः उदन्वन्तः पृथुवीचयः महान्तः तरङ्गाः येषु समुत्पद्यन्ते तादृशाः सागराः एनां पृथिवीं प्लावयिष्यन्ति मज्जयिष्यन्ति अतः त्वं त्वरस्व इति अस्मिन् श्लोके आग्रहः देवानां भगवन्तं प्रति। इदानीम् अद्यतनश्लोकः 81तमः श्लोकः 82तमः श्लोकश्च। अत्र पुनः देवानां प्रार्थना अस्ति। समुद्रे नौका यदि एकाकिनी नौका नाविकं विना चालकं विना नौका प्लवते चेत् किं भवति? दिग्विहीना इतस्ततः दिग्भ्रान्ता भवति। यस्यां दिशि वायुः वाति तत्र तां दिशं प्रति नौका गच्छति। किन्तु नाविकः चेत् निर्दिष्टां दिशम् उद्दिश्य सः गच्छति। प्रतिवातः वा भवतु, समवातः वा भवतु, विषमवातः वा भवतु, तरङ्गाः वा भवन्तु, नाविकः सम्यक् तद् चालयति तां नौकां। नाविकः इति पदस्य अत्र कर्णधारः इति पदप्रयोगः कृतः कविवरेण। नौकाचालकेन सहितां नौकां यथा नौका तादृशी नौका यथा न निमज्जति तथा भगवन् हे भगवन् त्वम् अस्याः पृथिव्याः कर्णधारः इव। तर्हि एषा कथं वा एतस्याः मज्जनं कथं वा भवति? यदि भवान् एतस्याः रक्षणं न करोति तर्हि एतस्याः मज्जनं भवति। किन्तु एषा तथा मा अवसीदतु। यथा नाविकयुक्ता नौका समुद्रे न निमज्जति तथा एतस्याः अपि मज्जनं न भवेत् इति देवानां कथनम्। इदानीं पठामः। करुणाधीनचित्तेन कर्णधारवती त्वया कोऽपि एकः अन्म्यूट् कृत्वा वदति चेत् सम्यक् भवति। मावसीदतु पृथ्वीयम् मावसीदतु पृथ्वीयम् महती नौरिवाम्भसि महती नौरिवाम्भसि करुणाधीनचित्तेन कर्णधारवती त्वया मावसीदतु पृथ्वीयम् महती नौरिवाम्भसि। अस्य पदच्छेदः करुणाधीनचित्तेन कर्णधारवती त्वया मा अवसीदतु पृथ्वी इयं महती नौः इव अम्भसि। एतस्य अन्वयार्थम् आदौ क्रियापदं किम् इति पश्यामः। अत्र क्रियापदं मा अवसीदतु अवसीदतु मा अवसीदतु इति क्रियापदं स्वीकुर्मः। क्षम्यताम्। मा अवसीदतु। का मा अवसीदतु?
इयं पृथ्वी मा अवसीदतु। कीदृशी पृथ्वी? कर्णधारवती पृथ्वी। केन कर्णधारवती अस्ति? केन नाविका सहितः? त्वया। कीदृशेन त्वया? करुणाधीनचित्तेन। कथम् इव मा अवसीदतु? अत्र उपमा अंभसि महती नौः इव। जले महानौका इव। अत्र वयम् आदौ अन्वयं कृत्वा अन्वयवाक्यं दृष्ट्वा तस्य प्रतिपदार्थं पश्यामः। अन्वयवाक्यम् एवम् अस्ति: करुणाधीनचित्तेन त्वया कर्णधारवती इयं पृथ्वी अंभसि महती नौः इव मा अवसीदतु। पृथ्वी मा अवसीदतु इति कर्तरिवाक्यम् अत्र श्लोके पृथ्व्या मा अवसद्यताम् इति कर्मणि। प्रतिपदार्थं पश्यामः। करुणाधीनचित्तेन दयापरतन्त्रहृदयेन त्वया भवता कर्णधारवती। कर्णधारस्तु नाविकः इति अमरकोशे। तर्हि नौका चालकसहिता अथवा नाविकयुक्ता इयं पृथ्वी, एषा भूमिः, अंभसि महती नौः इव, जले महानौका इव, मा अवसीदतु, मा निमज्जतु। अस्य भावार्थः एवमस्ति: नाविकवती नौका यथा सागरजले न निमज्जति तथा भवदधीना इयं भूमिः समुद्रजले मा निमज्जतु। नाविकसदृशे त्वयि जागृति सति, जागरूकतया रक्षिताय त्वयि सति भूमेः अंभसि मज्जनं न युक्तं किल इति अत्र भावः। अत्र पदविवरणं द्रक्ष्यामः। करुणाधीनचित्तेन, यस्य चित्तं कस्याः अधीने अस्ति? करुणायाः। करुणायाः अधीनं करुणाधीनं, करुणाधीनं चित्तं यस्य सः करुणाधीनचित्तः तेन इति भवेत्। अत्र किञ्चित् परिष्कारः विधेयः। कर्णधारवती, कर्णधारस्तु नाविकः इति अमरकोशे। कर्णधारः अस्याः अस्ति। अस्याः इत्युक्ते नौकायाः, नावः इति षष्ठी विभक्तिः। कर्णधारः अस्याः अस्ति इति कर्णधारवती तद्धितान्तं पदम्। वतुबर्थे वतु प्रत्ययः भवति। मा अवसीदतु, अवसीदतु इत्यस्य क्रियायाः अव उपसर्गपूर्वक सदिल् विशरणगत्यवसादनेषु इति धातोः बहवः अर्थाः सम्भवन्ति। अत्र कस्मिन् अर्थे भवति? अवसादनं, निमज्जनम् इत्यर्थे भवति। लोट् परस्मैपदी तमपुरुषः एकवचनं। सीदति इति लट् रूपं भवति। बहवः अर्थाः। गति इति कारणेन प्राप्नोति इति अपि आसीदति, आससाद इत्यादिकं वयं श्रुतवन्तः स्याम। निषीदति इत्युक्ते उपविशति, रघुवंशकाव्ये वयं दृष्टवन्तः। अवसीदति, निमज्जति अस्मिन् काव्ये अस्ति। प्रसीदति, प्रसन्नो भवति।
इदानीं विशरणार्थे अवसीदति, विशीर्यते, शृणाति इति वयं अर्थं शृणुमः। जीर्णं शीर्णं भवति इति, टु डीके इति अर्थे। निषीदति अधः उपविशति, टु सिट् इति अर्थे भवति। सीदति गच्छति गत्यर्थे भवति। अनन्तरम् एवं बहवः अर्थाः अस्य धातोः सम्भवन्ति। प्रसीदति अनुगृह्णाति, एवं उपसर्गस्य उपस्थितेः कारणेन अर्थपरिवर्तनं भवितुमर्हति। अतः एतस्य धातोः भिन्न अर्थाः सम्भवन्ति। एकवारं श्लोकं पठिष्यामः। करुणाधीनचित्तेन कर्णधारवती त्वया मावसीदतु पृथ्वीयं महती नौरिवाम्भसि। अधुना 82तमः श्लोकः। रशनारत्नरूपेण पयोधिरशना त्वया प्रशान्तदनुजक्लेशा परिष्करणमर्हति। रशनारत्नरूपेण पयोधिरशना त्वया प्रशान्तदनुजक्लेशा परिष्करणमर्हति। रशनारत्नरूपेण पयोधिरशना त्वया प्रशान्तदनुजक्लेशा परिष्करणमर्हति। अस्मिन् श्लोके सुन्दरं एकं चित्रं दर्शयति कविः। कल्पनां यदि कुर्मः, समुद्रः एव नीलः, अत्यन्तं विशालः रत्नानाम् आकरः सः। समुद्रः पुनः पृथिव्याः रशना इव शोभते, अतः एव समुद्ररशना इति पृथिव्याः नाम भवति। तस्यां पृथिव्याः या रशना अस्ति, मेखला, तस्यां मध्यमणिः इव भगवान् शेते। तर्हि रशनायाः रत्नरूपेण इति अर्थः भवितुमर्हति, अथवा रशनायाः रत्नम् इव, अथवा समुद्रमध्ये रत्नम् इव भगवान् देदीप्यमानः अस्ति इति अर्थद्वयम् अत्र भवितुमर्हति। वयम् अग्रे पश्यामः। एषा पृथिवी एतां मेखलां त्वम् अलङ्करोषि इति वदति कविः। रशनायाः अलङ्करणं त्वं भवसि, किन्तु कदा तद् भवितुमर्हति? यदा एषा प्रशान्तदनुजक्लेशा भवति, यदा दनुजानां पीड्यमाना अस्ति किल एषा, एतत् पीडनं यदा अपगच्छेत् तदा एषा प्रशान्ता भवति, सुखं प्राप्स्यति। तदा एतस्याः रशनायाः अलङ्काररूपेण रशनायाः प्रसाधनं भवितुं भवति चेत् उचितम् इति वदन्ति। इदानीमपि शोभसे, किन्तु कश्चन क्लेशः अस्ति तत्र। कः क्लेशः? भवान् तु अत्र शेते, किन्तु पृथिवी पीड्यमाना अस्ति। तर्हि एतस्याः पीडायाः अपनोदन अनन्तरं यदि भवान् शयनं करोति तर्हि तद् उचितं भवेत् किल इति देवानां प्रार्थना, निवेदनम् अस्ति।
अत्र क्रियापदमस्ति अर्हति। का अर्हति? पयोधिरशना, समुद्रमेखला। पयोधिरशना किम् अर्हति? परिष्करणम् अर्हति। केन? त्वया। कथं भूता सती एषा परिष्करणम् अर्हति? प्रशान्तदनुजक्लेशा सती। कीदृशेन त्वया? रशनारत्नरूपेण। अस्य अन्वयवाक्यम् इत्थं भवति। पयोधिरशना रशनारत्नरूपेण त्वया प्रशान्तदनुजक्लेशा सती परिष्करणम् अर्हति। अत्र परिष्कारः इत्युक्ते शुद्धिः इति अर्थः अपि भवति। अस्मिन् सन्दर्भे अलङ्करणम् इति अर्थः। प्रतिपदार्थं पश्यामः। पयोधिरशना, समुद्रमेखला, सागरमेखला। रशना रत्नरूपेण त्वया। त्वं कथमिव असि? रशनायाः उपरि विद्यमान मध्यमणिरत्न तुल्यः। तादृशेन त्वया प्रशान्तदनुजक्लेशा एषा परिष्करणम् अर्हति। इत्युक्ते एतस्याः क्लेशस्य अपनोदनानन्तरम् एतस्याः अलङ्करणं त्वं भवसि चेत् मध्यमणिरूपेण तदा युक्तं भवति इति भावः। परिष्करणं नाम अत्र अलङ्कारः इति। इदानीं भावार्थं पश्यामः। इयं पृथ्वी सागरमेखला। श्लोके अपि पठामः किल, समुद्ररशने देवी पर्वतस्तनमण्डले इति। तादृशम् अत्र पृथ्वी सागरमेखला भवति। जलधिशायी भगवान् अस्याः मेखलायाः मध्यनीलमणिरिव शेते। शेते इत्युक्ते तत्र तिष्ठति। किन्तु इयं पृथ्वी सम्प्रति दैत्यपीडाक्रान्ता सती क्लेशम् अनुभवति। अतः दैत्योपसंहारेण, दैत्यानां संहारेण अस्याः क्लेशम् अपनीय पश्चात् प्रसाधनरूपेण, अलङ्करणरूपेण शयनं युक्तं तव इति भावः देवानां कथनस्य। अत्र पदविवरणं पश्यामः। पयोधिरशना। पयः नाम जलम् अथवा क्षीरं। क्षीराब्धिशायी इति अपि अर्थं कर्तुं शक्नुमः। तर्हि पयांसि अस्मिन् धीयन्ते इति पयोधिः। पयोधिः रशना यस्याः सा। पयोधिरशना। रशना रत्नरूपेण। रशनायाः रत्नं रशनारत्नं। रशनारत्नस्य रूपमिव रूपं यस्य सः रशनारत्नरूपः इति एक व्याख्यानम्। अत्र व्याख्याने व्याख्यानकर्तारः वदन्ति यत् रूप इति पदस्य सदृशवाचकत्वमपि अस्ति। तन्नाम तुल्य, सदृश, कल्प इति वत् यथा पदानि भवन्ति तथापि रूपपदस्य प्रयोगः भवितुमर्हति। तर्हि एवमपि भवति। रशनारत्नेन रूपं तेन तुल्यम् इति वदामः किल, तत्तुल्यं। तादृशं रशनारत्नरूपम् इत्युक्ते रशनारत्नेन रूपं तत्सदृशम्। अथवा षष्ठी अपि भवितुमर्हति। रशनारत्नरूपं तेन। प्रशान्तदनुजक्लेशा। दनुजानां क्लेशाः दनुजक्लेशाः। प्रशान्ताः दनुजक्लेशाः यस्याः सा। बहुव्रीहिः। अर्हति अर्हपूजायां परस्मैपदी लट्लकारः प्रथमपुरुषः
एकवचनं योग्या भवति इति अर्थः। रक्षण अनन्तरमेव किल परिष्करणं सौन्दर्यवर्धनं शोभते। अत्र एषा एव अपाये अस्ति तर्हि मध्यमणि नीलमणि इव भवान् शोभते चेदपि तस्य सौन्दर्यस्य रसास्वादनं कर्तुं कोऽपि न शक्नोति, यतः सर्वे अपि भयभीताः भवन्ति, क्लेशापन्नाः भवन्ति। अतः आदौ एतस्याः पीडा निवारणं स्यात्, ततः परं तव एवं अस्यां यः विलासः अस्ति एवं मध्यनीलमणिरूपेण तत् इतोपि युक्तम् उचिततरं भवति, यतः भवान् एव एतस्याः रक्षकः, एकः रक्षकः इति पूर्वं कविना उक्तमासीत्। श्लोकं पठामः, एतस्य अलङ्कारभागं वयम् अग्रे पश्यामः। रशनारत्नरूपेण पयोधिरशना त्वया प्रशान्तदनुजक्लेशा परिष्करणमर्हति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेंकटेशाय वेदान्तगुरवे नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। शान्तिः शान्तिः शान्तिः। धन्यवादः भगिनी। धन्यवादः भगिनी। शुभरात्रिः। धन्यवादः भगिनी। शुभरात्रिः। किल शुभरात्रिः। धन्यवादः भगिनी।